भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानवशिष्याम् अवभस्यादाय अवपुरस्तादाय अवोत्तरादाय अवदक्षिणादाय अवरोधादाय अवाधरादाय सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तो तिष्ठति सर्वं जगदिदं तैलयमेष्यति सर्वं जगदिदं तै प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्त्रात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सरो गणादीन् पूर्वमुत्थार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसिताम् तारेण रुद्धाम् एकत्वमनुस्वरूपाम् गकारपूर्णरूपाम् अकारो मध्यमरूपाम् अनुस्वारश्चान्यरूपाम् बिन्दुरुत्तररूपाम् नादसन्धानाम् संहिता सन्धिः शेषा गणेशविद्या गणकऋषिः नित्यगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्तैर्बिभ्राणं मोषकध्वजाम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससाम् रक्तगन्धानुलेपाङ्गं रक्तपुष्पैः सुपूजिताम् भक्तानुकम्पिनं देवं जगत्कारणमच्युताम् आविर्भूतं सशिष्यादो प्रकृते पुरुषात् पराम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः एतद्धर्वशीर्षयोगीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेन बाध्यते स सर्वत्र गुणमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राहि
समशिष्याय न देयाम् यो यदि मोहादास्यति स पापेयान् भवति सहस्रावर्तनाद्यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमपि सिञ्चति समाग्नि भवति चतुर्ध्यामनसं जपति स विद्यावान् भवति विद्याधर्मणभाग्याम् ब्रह्माद्यावरणं विद्याम् अविवेपि कदाचनेति यो दुर्वान् कुरे यजति स वै श्रवणोपमो भवति यो लाभे यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्यार्थसमृद्धिर्यजते स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणाः सम्यक् ध्यायित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा